అందరికీ నమస్కారం అందరికీ ముందుగా రథసప్తమి శుభాకాంక్షలు ఆదిత్యుడు ఆరోగ్య ప్రదాత మనకి ప్రత్యక్ష దైవము సూర్యభగవానుడు మాఘమాసంలో రథసప్తమి నాడు సూర్య ఆరాధన విశేషమైన ఫలితాన్ని ప్రసాదిస్తుంది ఆ సూర్యభగవాను స్తుతిస్తూ ఒక చక్కని భజన కీర్తన ఈ కీర్తన రచించిన వారు శ్రీ గణపతి సచ్చిదానంద స్వామీజీ सप्तास्वरूढं स्वरूढं नक्षत्रमालं कोटिकिरणा भास्कराय सप्ता नक्षत्रमालं कोटिकिरणा श्वेतावर्णं स्फटिका शीलम् अग्निवर्णं भास्कराय श्वेतावर्णं स्फटिका शीलम् अग्निवर्णं भास्कराय सप्तास्वरूढं नक्षत्रमालं कोटिकिरणाभास्कराय प्रथमत विष्णो मध्यत सिम्भु अन्त्यब्रह्मा भास्कराय प्रथमत विष्णो मध्यतसिम्भु अन्त्यब्रह्मा भास्कराय सप्तास्वरूढं नक्षत्रमालं कोटिकिरणाभास्कराय छाया लोलं चन्द्रापालं गगनसञ्चारी भास्कराय छायालोलं चन्द्रापालं गगनसञ्चारी भास्कराय सप्तास्वरूढं नक्षत्रमालं कोटिकिरणाभास्कराय श्वेताराधं पूर्णाराधम् अस्तमहस्ता भास्कराय श्वेताराधं पूर्णाराधम् अस्तमहस्ता भास्कराय सप्तास्वरूढं नक्षत्रमालं कोटिकिरणाभास्कराय धगा ज्वालं दग्ध ज्वालं प्रज्वालङ्कृतभास्कराय धगाज्वालं दग्ध प्रज्वालङ्कृतभास्कराय सप्तास्वरूढं नक्षत्रमालं कोटिकिरणाभास्कराय अग्निवस्त्रं सचिदानन्दं सचिदानन्दा भास्कराय अग्निवस्त्रं सचिदानन्दं सचिदानन्दा भास्कराय सप्तास्वरूढं नक्षत्रमालं कोटी किरणा भास्कराय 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 भास्कराय